ओम व्याख्या मुद्रां करसरसिजय पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुंडरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्मां आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्य विचारः प्रचलति। अद्य बहोर्नैवदुत्तरपदभूम्नि उपसर्गास्वाङ्गं ध्रुवमपर्षु अभेर्मुखम् अपाच्च स्फिगपूतवीणाञ्जोध्वकुक्षिशीरनाम च अतेरकृत्पदे द्वित्रिभ्यां पादन्नमूर्धसु बहुव्रीहौ परादिश्छन्दसि बहुलम्। एतेषां सूत्राणां विषये विचारः अत्र अद्य प्रवर्तते। पूर्वं काशिकादृष्ट्या अनन्तरं भाष्यकारदृष्ट्या। अद्य व्याख्येयं प्रथमं सूत्रं वर्तते बहोर्नयवदुत्तरपदभूम्नि। एतस्य सूत्रस्य विषये तावत् काशिकाकारः कथयति यत् उत्तरपदार्थबहुत्वे यो बहुशब्दः वर्तते तस्मात् नय इव स्वरः भवति। नैव स्वरः भवति इत्यस्य किं तात्पर्यम्? अर्थात् नयसुभ्याम् इति सूत्रेण यादृश स्वरव्यवस्था वर्तते सा एव अत्रापि वर्तते। नयसुभ्याम् इति सूत्रं नयसुभ्यां परं यदुत्तरपदं तद् बहुव्रीहौ समासे अन्तोदात्तं भवति इति तत्र प्रतिपादितम्। एवम् अत्रापि उत्तरपदत्वेन यत्र बहु इति शब्दः वर्तते, उत्तरपद बहुत्वे यो बहुशब्दः वर्तते तस्मात् नय इव स्वरः भवति, अर्थात् उत्तरपदस्य अन्तः उदात्तः भवति। यदा अत्र नयसुभ्याम् इत्युक्तं बहोरपि तथा भवति, अर्थात् नयः परस्य यथा तत्र उत्तरपदस्य अन्तः उदात्तः भवति, एवम् अत्रापि बहुपरस्य बहु इति पूर्वपदात् परस्य उत्तरपदस्य अन्तः उदात्तः भवति। यथा अत्र बहुयवः देशः, बहवः यवाः यस्मिन् देशे, बहवः तिलाः यस्मिन् देशे, एवं बहुव्रीहि समासः अत्र वर्तते। अत्र उत्तरपद पदार्थ बहुत्वे यो बहुशब्दः वर्तते, भूतः अत्र बहुशब्दः अस्ति, तस्मात् अत्र बहुशब्दात् परः यः यवशब्दः तिलशब्दः सः अन्तोदात्तः भवति। कपि पूर्वम् इत्युक्तं बहोरपि तथा भवति। बहुकुमारिकः देशः इत्यत्र कपः पूर्वम्, अत्र ऋघटकः इकारः अत्र उदात्तः भवति। बहुवृश्लिकः इत्यत्रापि तथैव भवत्यं, बहुबन्धूकः इत्यत्रापि। ह्रस्वान्ते अन्त्यात् पूर्वम् इत्युक्तं, यत्र ह्रस्वान्तं भवति तत् अन्त्यात् पूर्वं भवति। यतोहि एतत् सूत्रमेव वर्तते ह्रस्वान्ते अन्त्यात् पूर्वं। ह्रस्वः अन्तः यस्य तदिदं ह्रस्वान्तम् उत्तरपदं समासो वा तत्र अन्त्यात् पूर्वम् उदात्तं भवति
कपि परतः नयसुभ्याम परम बहुव्रीहौ समासे यथा अव्रीहिकः अमाशकः सुयवकः सुव्रीहिकः सुमाशकः अत्रापि तथैव वर्तते। अत्र ह्रस्वान्तम् उत्तरपदं व्रीहि माश इति यव इति एवं वर्तते। अतः अत्र अन्त्यात् पूर्वः उदात्तः भवति। अत्र अन्त्यात् पूर्वः कः अन्त्यः भवति क तस्मात् पूर्वः हि घटकः बहुव्रीहिक अव्रीहिक इत्यत्र ह्री घटकः इकारः अमाशक इत्यत्र श घटकः इकारः एवं रूपेण तत्र उक्तं वर्तते। तथैव अत्र बहुशब्द विषयेपि अत्र बहुव्रीहिकः बहुमाशकः इत्यत्रापि अत्र अन्त्यात् पूर्वः उदात्तः भवति। नयः जर मर मित्रो मृताः इत्युक्तं वर्तते। अर्थात् नयः परः यः उत्तरपदत्वेन जर शब्दः मर शब्दः मित्र शब्दः मृत शब्दः तथैव अत्र बहुशब्दादपि परः अत्र जर शब्दः मर शब्दः मित्र शब्दः मृत शब्दः एते सर्वेपि उत्तरपदम् एतेषाम् अन्त्यः उदात्तः भवति इति एवं रूपेण अत्र विचारितमस्ति। पश्यामस्तावत् वयम् एतस्मिन् विषये भाष्यग्रन्थं भाष्यकारः कथयति प्रश्नः एव तत्र वर्तते। किमर्थं वहोर्नय वदति देशः क्रियते न नयसु बहुभ्यः इत्येव उच्यते। नयसुभ्याम् इति सूत्रं वर्तते। तत्रैव बहुशब्दस्यापि कथनं भवेत् नाम तत्र सूत्रं स्यात् नयसु बहुभ्यः इति सूत्रं स्यात्। तेन नयः परं सुपरं बहुपरं यत् उत्तरपदं तस्य अन्तः उदात्तः भवति अर्थः स्यात् तत्रैव कार्यमपि स्यात्। किन्तु तथो न उक्त्वा अत्र बहोर्नयवत् उत्तरपदभूम्नि अत्र कथम् अत्र एतत् सूत्रं कृतं। तत् सूत्रं विनैव पूर्वसूत्रेण नयसुभ्याम् इत्यत्र बहुपदस्य योजने एव समेषामपि एतेषां प्रयोगाणां सिद्धिः स्यात्। किमर्थम् अत्र प्रयासः द्वितीयसूत्रविधानस्य सूत्रकारस्य इति विषये विचारः प्रचलति। उच्यते नैवं शक्यं। कथं शक्यं नास्ति? तत्र उत्तरपदभूम्नि इति वक्ष्यति। उत्तरपदभूम्नि केवलं बहोरेव यथा स्यात् नयसुभ्यां मा भूत् एतदर्थम् एतत् सूत्रं पृथक् उक्तं वर्तते। एतत् कारणमस्ति। नैतदस्ति प्रयोजनम् एक योगेऽपि सति यस्योत्तरपदभूमा अस्ति तस्य भविष्यति। यदा एक योगोऽपि भवति भवद्भान् एवं भूतम् एतस्य प्रयोजनं दत्तवान् तदपि तर्कसङ्गतं न प्रतीयते। कथमिति? कारणमेवं वर्तते। नयसु बहुभ्यः इत्येवम् एकः योगः भवतु नाम एक योगेऽपि हि सति यस्य उत्तरपदभूमा अस्ति तस्य भविष्यति। अर्थात् सूत्रमेव इत्थं स्यात् नयसुभ्यां बहुभ्यः उत्तरपदभूम्नि एवं एतस्य सूत्रं स्यात्। पृथक् सूत्रं न भवेत् इत्यादि। कस्य चास्ति? बहोरेव अस्ति। न इत्यस्य नास्ति, सु इत्यस्य नास्ति, केवलं बहो वर्तते। तो बहोरेव स्यात्। इदं तर्हि न गुणादयो अवयवः इति वक्ष्यति। गुणादयः अवयवः न भवन्ति। तद् बहोरेव यथा स्यात् नयसुभ्यां मा भूत् उच्यते। एतदपि प्रयोजनं नास्ति। कथम्? एक योगेऽपि हि सति यस्य गुणादयः अवयवाः सन्ति तस्य भविष्यति, यस्य न सन्ति तस्य न भविष्यति। कस्य च सन्ति? बहोरेव। तो बहोरेव स्यात् नयसुभ्याम् इत्यत्र न स्यात्। अतः अत्र उत्तरं पठति।
किमुत्तरं वदति भाष्यकारः बहोर्नैवदुत्तर पदाद्युदात्तार्थम् अर्थात बहोर्नैवत अतिदेशः क्रियते उत्तरपदस्य आद्युदात्तार्थम् उत्तरपदस्य आद्युदात्तम् यथा स्यात् विदेशस्थमपि यन्नयः कार्यं तदपि बहोर्यथा स्यात् नयः जर मर मित्र मृताः इति एकं सूत्रं वर्तते तेनापि अत्र विधानं स्यात् अजरः अमरः बहुजरः बहुमित्रः बहुमृतः अत्र विदेशस्थमपि यथा स्यात् विदेशमस्ति इत्युक्ते यथा अन्यत्रापि वर्तते इति कृत्वा तस्य ग्रहणं वर्तते अत्र यतो हि एतत् यत् सूत्रं वर्तते नयो जरमर मित्राः मृताः एतत् सूत्रं तावत् अत्र नय यथा नयपरस्य सुपरस्य जरमर मित्र इत्येषां तत्र कार्यं करो तथैव अत्रापि स्यात् तेन अत्र कश्चन दोषः न भवति अतः अत्र मुख्यं प्रतिपाद्यं वर्तते एतस्य नयः जरमर मित्र मृताः इतिवत् बहु शब्दस्यापि योजने यथा स्यात् एतदर्थम् एतत् उक्तं वर्तते इत्थम् एतस्य सूत्रस्य विचारः भगवता भाष्यकारेण अत्र कृतः वर्तते अधुना वयम् अपरं सूत्रं पश्यामः उत्सर्गास्वाङ्गं ध्रुवमपर्षु किं करोति एतत् सूत्रम् एतत् सूत्रं कथयति उपसर्गात् परम यत् स्वाङ्गं ध्रुवम् किन्तु तत्र परशु शब्दः न भवेत् परशु वर्जितं किं भवति अन्तोदात्तं भवति कुत्र बहुव्रीहौ समासे यथा अत्र प्रपृष्ठः प्रगतं पृष्ठं यस्य या प्रकृष्टं पृष्ठं यस्य इत्येवम् अत्र बहुव्रीहि समासः एवं प्रकृष्टम् उदरं यस्य प्रकृष्टः ललाटः यस्य अत्र बहुव्रीहि समासः प्रइत्युपसर्गः वर्तते तत्र स्वाङ्गं भवति पृष्ठम् उदरः ललाटः अत्र परशु शब्दः नास्ति अतः पृष्ठशब्दः उदरशब्दः ललाटशब्दः एते सर्वेपि शब्दाः उत्तरपदत्वेन अत्र विद्यमानाः अनेन सूत्रेण अन्तोदात्ताः भवन्ति अर्थात् उत्तरपदम् अन्तोदात्तं भवति ध्रुवम् इत्येकरूपम् उच्यते ध्रुवम् इत्येकरूपम् उच्यते अर्थात् तस्य स्वरूपं तथैव सर्वदैव भवति कदाचित् भिन्नं न भवति इत्यर्थः ध्रुवमस्य शीतम् इति यथा सततं यस्य प्रगतं पृष्ठं भवति स प्रपृष्ठः कदाचित् भवति कदाचित् न भवति एवं नास्ति उपसर्गात् इत्येव अत्र उच्यते तेन उपसर्ग भिन्नं च यत्र कुत्रापि पूर्वपदं वर्तते तत्र एतत् सूत्रस्य प्रवृत्तिर्न भवति यथा दर्शनीयः ललाटः यस्य स दर्शनीयललाटः अत्र न भवति एवं स्वाङ्गम् इति किं प्रश्नः भवति स्वाङ्गवाची शब्दः उत्तरपदे स्यात् उच्यते प्रशाखावृक्षः प्रशाखावृक्षः इत्यतः शाखा शब्दः अत्र मनुष्यस्वाङ्गवाची नास्ति इति कृत्वा अत्र यद्यपि वृक्षशाखावाची वर्तते प्रशाखा प्रकृष्टाः शाखाः यस्य वृक्षस्य सः प्रशाखा वृक्षः यत्र शाखा इति शब्दोऽपि अवयवः वर्तते किन्तु अत्र प्राण्यङ्गवाची अर्थात् मनुष्याङ्गवाची नास्ति इति कृत्वा अत्र तस्य प्रवृत्तिर्न भवति ध्रुवमिति उद्बाहुः
उद्गतौ बाहू यस्य स उद्गत बाहू। अत्र बाहूनाम् उद्गतत्वं सर्वदैविरभवति, कदाचित् क्रियते कदाचित् न क्रियते। बाहोः उद्गतत्वं सर्वदैव न भवति। अतः अत्र उद्बाहु इत्यत्र ध्रुवत्वं नास्ति, इद्गत्वात्र न प्रवर्तते। अतः सर्वत्र अत्र अन्तोदात्तता जायते। एवं अपरश्विति किम्? अपरशु परशु शब्दः न स्यात्। उत्परशुः विपरशुः अत्र न भवति। कथम्? अत्र परशु शब्दः एव प्रयुक्तः वर्तते, यद्यपि साङ्गवाचित्वम् अपि अस्ति, उपसर्गात् परत्वम् अपि स्रवम् अस्ति, किन्तु अपरशु इत्युक्तं वर्तते सूत्रे, ध्रुवम् अपरशु। अतः अत्र कार्यं नैव जाते। अत्र भाष्यकारः एतस्य सूत्रस्य व्याख्याने कथयति, अत्र पूर्वमत्र विचारः प्रवर्तते, नित्यं यद् एकरूपं तत् इह ध्रुवं गृह्यते। अत्र निर्ललाट इति निर्गतं ललाटम् अस्य निर्ललाटः अत्र न भवति। ललाटस्य नित्यं निर्गमनात् ध्रुवत्वम् अत्र वर्तते। निर्गतं ललाटम् अस्य अत्र निर्गत ललाटः इति वर्तते। अत्र ललाटस्य नित्यं निर्गमनात् ध्रुवत्वम् अत्र वर्तते। यत्र तथा न सदनभेदः उद्बाहु कुरुषे तत्र न भवति। अत्र वार्तिककारः कथयति, मुखस्यान्तोदात्तत्वात् उपसर्गात् स्वाङ्गं ध्रुवम्। मुखस्य अन्तोदात्तत्वात् उपसर्गात् परं यत् स्वाङ्गं तत् ध्रुवं भवति विप्रतिषेधे। यथा अत्र मुखस्य अन्तोदात्तत्वस्य अवकाशः भवति गौरमुखः श्लक्ष्णमुखः अत्र प्रवर्तते। एवं उपसर्गास्वाङ्गं ध्रुवम् अपरशु इति सूत्रस्य अवकाशः भवति प्रस्फिक् प्रोदरः इति। प्रमुखः इत्यत्र उभयोः प्राप्तिर्भवति। अत्र उभयोः प्राप्तिर्भवति। तेन कस्य विधानं भवतु इति अत्र प्रश्नः जायते। तदा उच्यते, अत्र परत्वात् उपसर्गास्वाङ्गं ध्रुवं परशु इत्यनेनैव कार्यं सिद्ध्यति। उपसर्गास्वाङ्गं ध्रुवं परशु इत्येतद् भवति विप्रतिषेधेन। एवम् अत्र प्रवर्तितं वर्तते। अत्र एवं एतस्य सूत्रस्य विषये विचारः अत्र सञ्जातः। अत्र किञ्चित् विचारणीयः विषयः वर्तते। यत् अत्र गौरमुखः अत्र उक्तं वर्तते भाष्ये, मुखस्य अन्तोदात्तस्य अवकाशः गौरमुखः श्लक्ष्णमुखः। तो अत्र केन सूत्रेण कार्यं क्रियते तदुच्यते। अत्र सूत्रं भवति मुखं स्वाङ्गमित्येव। गौर इव मुखं यस्य इति गौरमुखः। अत्र मुखं स्वाङ्गम् इति सूत्रेण उत्तरपदस्य अन्तः उदात्तः भवति इति एतस्य तात्पर्यं वर्तते। अग्रे तावत् अत्रैव पुनः विचारः प्रवर्तते। कः पुनः अत्र विशेषः? तेन वा सति अनेन वा, अर्थात मुखं स्वाङ्गम् इत्येतत् सूत्रेण विधाने सति उचितं भवति, अथवा उपसर्गात् स्वाङ्गं ध्रुवं परशु इति सूत्रेण विधानेन कार्यं सम्यक्तया सिद्ध्यति। यतोहि उभयमपि सूत्रं तदेव कार्यं करोति। अतएव अत्र कः पुनरत्र विशेषः? तेन वा सत्यनेन वा सति उच्यते। अत्र विधिः वर्तते। एकः उत्सर्गः अपरः अपवादः। सापवादः स विधिः। अर्थात् उत्सर्गात् स्वाङ्गं ध्रुवं परशु इति सूत्रं
अबाधत्वात् प्रबाध्य प्रवर्तते। अयं पुनः निरपवादः अव्ययात् तस्य प्रतिषेधः अपवादः अव्ययात् तस्य प्रतिषेधः अत्र अपवादः भवति। तो एवं अत्र विचारः सञ्जातः भगवता भाष्यकारेण। अग्रे सूत्रं वर्तते अभेर्मुखम् अपाच्य इति सूत्रद्वयमादाय अत्र भाष्यग्रन्थः वर्तते। अतः पूर्वम् अनयोः सूत्रयोः विषये काशिकादृष्ट्या पूर्वं वयं विचारयामः। अत्र अभेर्मुखम् इत्यस्य व्याख्यानं कुर्वन् काशिकाकारः कथयति अभेः उत्तरं मुखम् अन्तोदात्तं भवति अभिमुखः बहुव्रीहि अयं प्रादिसमासो वा। अभिगतं मुखं यस्य स अभिगतः अभिगतं च अभिगतः एवं रूपेण अत्र प्रादिसमासः अपि भवितुमर्हति। तर्हि अभिमुखम् इति स्यात्। अभिभावे तो समासान्तोदात्तत्वेनैव सिद्धम्। यदा प्रादिसमासः भवति प्रादिसमासः नाम तत्पुरुषसमासः। अभिभाव समासः भवति समासान्तोदात्तत्वमेव स्यात्। उपसर्गात् स्वाङ्गम् इति सिद्धे बहुवचनम् अबहुव्रीह्यर्थम्। अर्थात बहुव्रीहि समासः भवति तर्हि उपसर्गात् स्वाङ्गं ध्रुवं परशु इति सूत्रेणैव सिद्धम्। अतः एतत् सूत्रं किमर्थं वर्तते अभेर्मुखम्? एतत् सूत्रं वर्तते अबहुव्रीह्यर्थं। यत्र बहुव्रीहि समासः न भवति तत्र विषयो भवति। अध्रुवार्थम् अथ च यत्र ध्रुवत्वं नास्ति। स्वाङ्गार्थं च केवलं स्वाङ्गस्य विग्रहणं भवति स्वाङ्गसामान्यस्य। तेन अभिमुखाशाला अत्रापि कार्यं भवति अर्थात् अत्रापि अन्त्यम् उदात्तं भवति। अपाच्च अपात् च उत्तरं मुखम् अन्तोदात्तं भवति। अर्थात् अपशब्दात् परं मुखम् अर्थात् मुख शब्दः अन्तोदात्तः भवति। अपमुखः अपमुखम् अव्ययभावप्यत्र प्रयोज्यते। अपगतं मुखं यस्य स अपगतमुखः। एवं मुखं परित्यज्य अपमुखम् एवं अव्ययभाव समासोऽपि अत्र भवति। तत्रापि हि परिप्रत्युपापा वर्ज्यमाना होरात्रा वैवेषु इत्यनेन अत्र कार्यं जायते। प्रश्नः भवति इत्यस्यापि योजनं पूर्वसूत्रेव भवन् नाम कथम् अत्र पृथक्तया उक्तम्? अर्थात् अत्र अपाभिभ्यां मुखम् इति सूत्रं पृथक्तया स्यात्। किमर्थम् अत्र पृथक् पृथक् कृतम् इति प्रश्नः। उच्यते योग विभागः उत्तरार्थः। उत्तरसूत्रेषु अत्र आवृत्तिः स्यात् एतदर्थम् अत्र पृथक्तया सूत्रं कृतं वर्तते। तो इत्थम् अत्र विचारः काशिकादृष्ट्या वर्तते। अधुना भाष्यकारदृष्ट्या वदामः। किमर्थं वक्तुमुच्यते? एवमेव प्रश्नः अत्रापि वर्तते। प्रश्न उत्तरं भवति न उपसर्गात् स्वाङ्गं ध्रुवम्। उपसर्गात् स्वाङ्गं कुत्रचित् ध्रुवं नास्ति एतदर्थम् अत्र पृथक्तया एतत् सूत्रं कृतम्। अन्यथा उपसर्गात् स्वाङ्गं ध्रुवम् अमर्षु इति सूत्रेणैव सिद्धं स्यात्। तो अभेर्मुखम् अपाच्य अध्रुवार्थम्। अभेर्मुखम् अपाच्य अध्रुवार्थम् यत्र ध्रुवत्वं नास्ति तत्रापि एतस्य प्रवृत्तिः स्यात्। अबहुव्रीहो अर्थः वा यत्र बहुव्रीहि समासः तत्रापि एतस्य प्रवृत्तिः स्यात्। बहुव्रीहिरिति वर्तते अबहुव्रीहि अर्थः अयम् आरम्भः। इत्येवम् एतत् सूत्रस्य व्याख्यानम् अत्र भाष्यकारः कृतवान्। अग्रे सूत्रं वर्तते स्फिग पूत वीणाञ्जोद्वकुक्षिसीर नाम नाम च। कोऽर्थः एतस्य सूत्रस्य? प्रकाशिकाकारः वदति स्फिग पूत वीणा अंजस अध्वन कुक्षि इत्येतानि उत्तरपदानि सीरनामानि च यत्र भवन्ति नाम शब्दश्च तदा अपात उत्तराणि एतानि अन्तोदात्तानि भवन्ति। अर्थात अपात पराणि एतानि स्युः। स्फिग प्रभृतीनि यथा अपस्फिगम अपपूतम अपवीणम अपाञ्जः अपाध्वा अत्र सर्वत्र अत्र अपस्फिगम
अपपूतम अपवीणम एतत्र एतेषु अत्र अव्ययीभाव समासः वर्तते। अपाञ्जः अपाध्व अत्र गति समासः उपसर्गादध्वनः इति यदा समासान्तः नास्ति तदा अनेन अन्तोदात्तत्वं भवति। तस्मिन् हि सति अच प्रत्ययस्य चित्वादेव अत्र अन्तोदात्तता सिद्ध्यति। चिता इति सूत्रेण अन्तोदात्तः एव भवति। अनित्यश्च समासान्तः एतदेव इति ज्ञापकम्। यतो हि समासान्तः समासान्तप्रत्ययः अनित्यः। यतो हि अत्र अनेनैव अन्तोदात्तत्वं सिद्ध्यति। किं पुनः अत्र तथा विधानेन अतएव तत्र यतो हि चिता इति सूत्रेण यत् स्वरविधानं तत् समासान्त अच प्रत्ययम् आदाय वर्तते। किन्तु अच प्रत्ययः सर्वदैव न भवति, कदाचित् भवति कदाचित् न भवति। वैकल्पिकी प्रवृत्ति तस्य सत्त्वात् इति कृत्वा अत्रापि एतत् सूत्रम् उक्तं वर्तते। अतएव अत्र उच्यते अनित्यस्य समासान्तः इत्यदेव ज्ञापकं भवति। अपकुक्षी अपशीरः अपहलम् अपलाङ्गलम् अपनाम अत्र सर्वत्र प्रातिसमासः बहुव्रीहिसमासः अव्ययीभावः। अपकुक्षी इत्यत्र अव्ययीभावः, अपशीरः इत्यत्र बहुव्रीहिः, अपलाङ्गलम् अपहलम् अत्रापि अव्ययीभावः, अपनाम इत्यत्र गतिसमासः। एवं स्फिगपूतकुक्षीणां ग्रहणम् अबहुव्रीह्यार्थं वर्तते, अध्रुवार्थं वर्तते, अस्वाङ्गार्थं च वर्तते। एवं काशिकाकारः अत्र प्रतिपादयति। भाष्यकारः अत्र अधिकं न ब्रूते, केवलम् एवमेव कथयति। स्फिगपूतग्रहणं किमर्थं न उपसर्गास्वाङ्गं ध्रुव इत्येव सिद्धम्। अर्थात स्फिग इति पूत इत्यत्र ग्रहणस्य का आवश्यकता? उपसर्गास्वाङ्गं ध्रुवं परशु इत्यनेनैव सिद्धं स्यात्। उच्यते स्फिगपूतग्रहणं च अध्रुवार्थम् अव्रीह्यर्थम् अत्र स्फिगपूतग्रहणं वर्तते। यत्र अध्रुवः ध्रुवार्थः न विवक्षितः, यत्र बहुव्रीहिसमासः न विवक्षितः तथापि स्वरव्यवस्था स्यात्। एतदर्थम् इत्थम् उक्तं वर्तते भगवता भाष्यकारेण। अग्रे तावत् सूत्रं वर्तते अतेरकृत्पदे। अतेरकृत्पदे इति सूत्रविषये काशिकाकारः कथयति। अत्र अति इति उपसर्गात् परं कृदन्तं पदशब्दश्च अन्तोदात्तः भवति। यथा अत्यङ्कुशो नागः, अंकुशम अतिक्रांतः अत्यंकुशः नागः, कशम अतिक्रांतः अतिकशः अश्वः। अत्र एते अत्यंकुशः अतिकश्वः अत्र प्रातिसमासः। पदशब्दः खल्वपि पदशब्दस्यापि अत्र भवति। अतिपदा शक्कुरी पदम अतिक्रांत इति अतिपदा शक्कुरी। अकृत्पदे इति किम्? अतिकारकः। अत्र कृत्पदे न भवति, अतिकारकः अत्र कारक शब्दः। अत्र कृत्पदं वर्तते, अतः एतस्य प्रवृत्तिर्न भवति। अतः अतिकारकः इत्यत्र उपसर्गास्वाङ्गं ध्रुवं परशु इत्यस्य प्रवृत्तिर्नास्ति। किन्तु अत्र गतिकारकोपदात् कृति सूत्रेण अत्र स्वरव्यवस्था जायते। अतेर्धातु लोप इति वक्तव्यम्। अतः परस्य धातु लोपः भवति। इह माभूत शोभनः गार्ग्यः अतिगार्ग्यः अत्र न भवति, यतो यत्र धातु लोपः नास्ति। इह च यथा स्यात् अतिक्रान्तः कारकात् इति अतिकारकः अत्र भवति। तो एवं अतेरकृत्पदे इत्यस्य विषये विचारः वर्तते। भाष्यकारः अत्र एतदेव कथयति यत् अतेर्धातुलोपे अतेः धातुलोप इति वक्तव्यम्। अकृत्पदे इत्युच्यमाने इह च प्रसज्येत शोभनागार्ग्यः अतिगार्ग्यः अत्रापि स्यात्। तस्य विषये
अत्र अतिकारकः इति विषये अत्र कैयटः कथयति कारकम् अतिक्रान्तः इति समासः अतिशब्दः वृत्तिविषये क्रान्तार्थवृत्तिः इति क्रमेः अप्रयोगेव अत्र लोपः स्वरव्यङ्ग्यश्चात्र धातुलोपः यदा पूर्वपद प्रकृतिस्वरः तदा शोभनः कारकः इति अतिकारक शब्दस्य अर्थः भवति। एवं अत्र विचारः भाष्यग्रन्थे वर्तते। तस्मिन् सूत्रे अग्रे तावत् सूत्रं वर्तते द्वित्रिभ्यां पादन्नमूर्धसु बहुव्रीहौ। एतस्य सूत्रस्य तात्पर्यं काशिकाकारः वदति यत् द्वित्रि इत्येताभ्याम् अत्र परम् उत्तरपदेषु यत् पादशब्दः दत्तशब्दः मूर्धन्यशब्दः तो इत्येतेषु उत्तरपदेषु यः बहुव्रीहि समासः तत्र विकल्पेन अन्तः उदात्तः भवति। यथा द्वौ पादौ अस्य इति द्विपाद, त्रयः पादाः यस्य स त्रिपाद, द्वौ दन्तौ यस्य स द्विदन्, त्रयः दन्ताः यस्य स त्रिदन्। एतेषां समेषामत्र स्वरूपम् अत्र दर्शितम्। पाद इति कृताकार लोपः पादशब्दः, अत्र पात इति यः शब्दः अत्र दत्तः वर्तते। तो यस्य अकारस्य लोपः भवति एवं भूतः पादशब्दः सः। दद इति कृत ददादेशः दन्तशब्दः वर्तते। मूर्धन इति तु अकृत समासान्तः नान्तः एव मूर्धन शब्दः अत्र विवक्षितः। तस्य एतत् प्रयोजनम्, एतेषां समेषां प्रयोजनं किमस्ति तदा उच्यते। अत्र एतेषां यत् प्रयोजनं वर्तते यत् असत्यपि समासान्ते अन्तोदात्तत्वं यथा स्यात्, एतदर्थम् एतत् सूत्रं वर्तते। एतदेव ज्ञापकम् अनित्यः समासान्तः भवति। यद्यपि अत्र समासान्तः क्रियते तदापि बहुव्रीहेः कार्यत्वात् तदेकदेशत्वात् च समासान्तस्य अन्तोदात्तत्वं पक्षे भवत्येव। द्विमूर्धः त्रिमूर्धः अत्र वर्तते प्रत्ययः। द्वित्रिभ्याम् इति किं? कल्याणमूर्धः अत्र न भवति। तो यत्र किमस्ति अत्र द्विशब्दः त्रिशब्दः न प्रयुक्तः नास्ति, कल्याणशब्दः प्रयुक्तः, अतः अत्र एतस्य प्रवृत्तिः न भवति। एवमेव पादादिष्यति किं? पादन्मूर्धसु एतेव शब्दः स्युः। द्विहस्तमत्र हस्तशब्दः वर्तते, अतः न भवति। बहुव्रीह्यो इति किं? द्वयोः मूर्धा इति द्विमूर्धा अत्र पुरुषमासः भवति। एवं एतद् विषये व्याख्यानमत्र जातम्। भाष्यकारः एतस्य सूत्रस्य विषये कथयति किमिदं द्वित्रिभ्यां मूर्धनि अकारान्त ग्रहणम्, अर्थात् मूर्धनि यत् अकारान्त ग्रहणं स्यात्, आहुषित नकारान्त ग्रहणम्। प्रश्नः भवति कश्चात्र विषये नकारान्तस्य वा ग्रहणं स्यात् अकारान्तस्य वा ग्रहणं स्यात्। एतद्विषये यः एवं भूतः प्रश्नः सञ्जातः भाष्यकारस्य तद्विषये कैयटः किञ्चित् चिन्तयति। सः कथयति ननु च आकारान्त निर्देशे मूर्धेषु इति भाव्यम्, अर्थात् पादन् मूर्धेषु इति सूत्रे भवतु। मूर्धसु इति कथम्? अतः समासान्त प्रत्यय सति मूर्धसु इति नहीं, अभी तो मूर्धेषु इति स्यात्। अतएव प्रश्नः भवति मूर्धसु इत्युक्तं तत्र अकारान्तस्य ग्रहणं भवति, आहुषित नकारान्तस्य ग्रहणं भवति। कत् उच्यते न शब्दाश्रयं द्वैतं किन्तु कार्यभेदाश्रयं। यदा समासान्तस्य अन्तोदात्तत्वं विधीयते तदा नित्यस्य समासान्तः इति पक्षः। यदा अकारान्तग्रहणमेव सामर्थ्यात् भवति, यदा तु उत्तरपदस्य अन्तोदात्तः इति पक्षः तदा कृतेपि समासान्ते तस्य उत्तरपदे अन्तर्भावात् नकारान्तस्य स्वरविधिः इति पक्षद्वयमादाय अयं भूतः विचारः अत्र सञ्जातः।
द्वित्रिभ्यां मूर्धन्यकारान्त ग्रहणं चेत् नकारान्तस्योपसंज्ञानम् अत्र अपरं वार्तिकं वर्तते। द्वित्रिभ्यां मूर्धनि अकारान्त ग्रहणं स्वीक्रियते चेत् अर्थात् मूर्धन शब्दात् नकारान्तः अत्र उच्यते। तर्हि किं भवति चेत् नकारान्तस्य उपसंज्ञानं करणं नकारान्तस्य प्रयोगः भवति। यथा द्विमूर्धा द्वे मूर्ध्नि यस्य असौ द्विमूर्धा त्रयः त्रीणि मूर्धानि यस्य सः त्रिमूर्धा एवं नकारान्तस्य अत्र प्रयोगः वर्तते। अतएव अत्र भाष्यकारः समर्थयन् कथयति अस्तु तर्हि नकारान्तस्य ग्रहणं भवतु न। पुनः अत्र दोषादीते नकारान्ते अकारान्तस्य नकारान्ते सति अकारान्तस्य उपसंख्यानं कर्तव्यम्। तो एवं अर्थमत्र प्रयोगः अत्र कृतः वर्तते। द्विमूर्धा त्रिमूर्धा अत्र अच् प्रत्यय समासान्ते अच् प्रत्यय स्थिति अत्र यं भूतः प्रयोगः अत्र सिद्ध्यति। तो इत्थम् अग्रे तावदुच्यते एतद् विषये एव उदात्त लोपात् सिद्धम्। अस्तु तर्हि नकारान्त ग्रहणम् अन्तोदात्तत्वे कृते लोपः उदात्त निवृत्ति स्वरेण अत्र सिद्धं भवति। उदात्त निवृत्ति स्वरेण किं सिद्ध्यति अनुदात्तस्य यत्र उदात्त लोपः यत्र उदात्तस्य लोपः भवति सः अनुदात्तः उदात्तः भवति। एवं प्रत्ययस्य उदात्तता अनेनैव सिद्धं भवति। पुनः अत्र प्रश्नः जायते इदम् इह सम्प्रदायम् अन्तोदात्तत्वं क्रियतां लोप इति किमत्र कर्तव्यम्। अर्थात् अत्र पक्षद्वयम् उपतिष्ठति। अन्तोदात्तं क्रियताम् अनेन सूत्रेण अन्तोदात्तस्य विधानं भवेन्नाम अथवा लोपस्य विधानं भवति। उच्यते परत्वात् लोपः अत्र क्रियते। तेन अत्र किं भवति उदात्त लोपः अत्र न भवति। तेन उदात्त लोपः न भवति अर्थात् मूर्धन शब्दः आद्युदात्तः इति कृत्वा उदात्तस्य लोपः न भवति। इदं तर्हि इदं हि सम्प्रदायम् अन्तोदात्तत्वं क्रियतां समासान्तः इति किमत्र कर्तव्यम्। अन्तोदात्तत्व विधानं भवतु नाम समासस्य इति सूत्रेण अथवा अत्र समासान्तः प्रत्ययः क्रियते किमत्र करणीयम्। उच्यते परत्वात् अन्तोदात्तत्वं करणीयम्। तदा उच्यते एवं भावं कथयति किन्तु समासान्तः नित्यः कृतेपि स्वरे प्राप्नोति अकृतेपि प्राप्नोति। कृताकृत प्रसंगे विधिर्नित्यः नित्यः समासान्तः कृतेपि अन्तोदात्तत्वे प्राप्नोति अकृतेपि अन्तोदात्तमपि नित्यं कृतेपि समासान्ते प्राप्नोति अकृतेपि समासान्ते प्राप्नोति। यदा उभयोः नित्यता वर्तते तर्हि अस्याम् अवस्थायां किं करणीयं तदा उच्यते अन्तोदात्तत्वम् एव अनित्यम् अत्र वर्तते। न कृते समासान्ते प्राप्नोति समासान्ते कृते न प्राप्नोति। परत्वात् लोपेन भवितव्यं परत्वात् लोपः तत्र स्यात्। एवं रूपेण अत्र विचारः प्रवर्तितः। तदा उच्यते अत्र किम् अत्र विचारणीयमस्ति सिद्धान्ततः अस्माभिः किं करणीयम् इति विषये अत्र भाष्यकारः कथयति यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम्। लक्षणान्तरेण अन्येन सूत्रेण निमित्तं विहन्यते निमित्तं नाश्यते न तत् अनित्यं तत् अनित्यं न भवति। प्रश्नः भवति न च समासान्ते एव अन्तोदात्तस्य निमित्तं विहन्ति। यदा अन्तोदात्तं भवति तर्हि निमित्तस्य हानिस्तु जायते एव। उच्यते अवश्यम् किन्तु लक्षणान्तरं लोपः प्रतीक्षा अन्येन सूत्रेण यत्र अनुदात्तस्य यत्र उदात्त लोपः इत्यत्र उदात्तस्य यदा उदात्तस्य लोपः भवति तदा अनुदात्तस्य उदात्तत्वं भवति। तो अन्तोदात्तत्वे कृते समासान्तः टीलोपः टीलोपे कृते उदात्त निवृत्ति स्वरेण अत्र उदात्तता भवति। एवं भूतः अत्र विचारः कृतः वर्तते। तर्हि अत्र किं करणीयम् युक्तं पूर्वदं विचारयितुं ननु अनेन
असंदिग्धेन नकारांत ग्रहणेन भवितव्य, अर्थात नकारांत से ग्रहण स्यात्, अकारांत से ग्रहण मूर्धन शब्द से न स्यात्। यावता मूर्धन इत्युच्यते, मूर्धस्सु इति कथनं वर्तते सूत्रे, तन्नकारांत से ग्रहणम्। यदि अकारांत से ग्रहणं स्यात् तदा मूर्धेषु इति कथनं सूत्रे स्यात्। तो सैषा समासान्तार्था विचारणा, अतः समासान्तः करणीय वा नित्य समासान्तः अनित्यो वा इति अत्र विचारः भवति। एवं तर्हि आचार्यः ज्ञापयति विभाषा समासान्तः, समासान्त प्रत्ययस्य विकल्पेन प्रवृत्तिर्भवति। एवं विचारः एतस्मिन् सूत्रे प्रवर्तते। अग्रे तावत् सूत्रं वर्तते परादिश्छन्दसि बहुलम्। परादिश्छन्दसि बहुलम् इति सूत्रविषये अत्र काशिकाकारः वदति यत् छन्दसि विषये परादिः उदात्तः भवति, परस्य आदिः उदात्तः भवति। प्रश्नः भवति अत्र परशब्देन कस्य ग्रहणम्? उच्यते परशब्देन अत्र सक्त शब्दः एव गृह्यते। सक्त शब्दस्य केवलं ग्रहणं भवति। अंजि सक्थमालभेत्, अंजि सक्थमालभेत् तत्र सक्त शब्दः अत्र वर्तते। तत्र परस्य आदिः उदात्तः भवति। त्वाष्टौ लोमश सक्थौ, अत्रापि परः सक्त शब्दः तस्य आदिः उदात्तः भवति। ऋज्रि बाहुः वाक्पतिः चित्पतिः, अत्र सर्वत्र आद्युदात्तता भवति। तो एवं अत्र काशिकाकारः कथयति त्वाष्टौ ऋजु बाहुः वाक्पतिः चित्पतिः। अत्रापि एतस्य प्रवृत्तिः जायते। परादिश्च परान्तश्च पूर्वान्तश्च पूर्वान्तश्चापि दृश्यते, पूर्वादयश्च दृश्यन्ते, व्यत्ययो बहुलं ततः। व्यत्ययेन एतेषां भवति। परादिः अपि दृश्यते, परान्तः अपि दृश्यते, पूर्वान्तः अपि दृश्यते, एवं पूर्वादयः अपि दृश्यन्ते। एवं व्यत्ययो बहुलत्वेन व्यत्ययेन स्वर व्यवस्था भवति। एतेषां समेषाम् उदाहरणम् अत्र दीयते। तेन परादि इत्यस्य उदाहरणं तु जातं। किम् उदाहरणमस्ति? उदाहरणं भवति अंज सक्थम् आलभेत् लोमश शक्तौ इति। अत्र एतत् उदाहरणं परादेः वर्तते। परान्तस्य उदात्त प्रकरणे त्रिचक्रादीनां छन्दसि उपसंख्यानम् इति वार्तिकं वर्तते। त्रिबन्धुरेण त्रिवृतारथेन त्रिचक्रेण, अत्र परस्य अन्तः उदात्तः भवति। त्रिबन्धुरेण अत्र बन्धुः शब्दस्य अन्तः उदात्तः भवति। पूर्वान्तः पूर्वपदान्तोदात्त प्रकरणे मरुवृद्धादीनां च छन्दसि उपसंख्यानं मरुद्वृद्धः, अत्र मरुत् शब्दः अत्र मरुत् शब्दात् परः, अत्र वृद्ध शब्दः अन्तोदात्तः। एवं पूर्वान्त विषये चिन्तनं। परादि विषये पूर्वपदाद्युदात्तत्व प्रकरणे दिवोदाशादीनां छन्दसि उपसंख्यानम् इति वार्तिकेन दिवोदाशाय सामगाय इत्यादिषु स्थलेषु अत्र पूर्वपदस्य आदिः उदात्तः भवति। तो इत्थम् एतत् सूत्रस्य विषये अत्र भाष्ये चिन्तितं काशिकायाम्। अधुना भाष्य विषये वदामः। भाष्यकारः परादिश्छन्दसि इति विषये अत्र अत्यल्पम् इत्युच्यते, अर्थात् इतः अपरमपि किञ्चित् कथनीयं वर्तते। तादृशं वार्तिकं प्रस्तौति। परादिश्च परान्तश्च पूर्वान्तश्चापि दृश्यते, पूर्वादयश्च दृश्यन्ते, व्यत्ययो बहुलं स्मृतम्। अत्र परादिः पूर्वं कथितः, परान्तः अपि तथैव भवति, पूर्वन्तश्चापि दृश्यते। एवं एतद्विषये अत्र चिन्तितम्। अग्रे तावत् अत्र वार्तिकं भवति अन्तोदात्त प्रकरणे त्रिचक्रादीनां छन्दसि। अन्तोदात्त प्रकरणे त्रिचक्रादीनां छन्दसि उपसंख्यानं करणीयं। तेन अत्रापि परस्य अन्तः उदात्तः भवति। त्रिचक्रेण, त्रिबन्धुवरेण, त्रिवृता, अत्र सर्वत्र यः उत्तरपदस्य अन्त्यः सः उदात्तः भवति। तो इत्थम् अद्य
महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्यापि पूर्णता वर्तते। स्वस्तः षष्ठाध्यायस्य तृतीयपादस्य विषये विचारः भवितुमर्हति। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।